द्वादशैतानि नामानि यपठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमेऽर्थः संग्रामे संकटे चैव विघ्नस्य न जायते शुक्लाम्बरधरं देवं शुचिवर्णं चतुर्भुजं सर्वदनं ध्यायेत् सर्वविघ्नोपशान्तये अभिषिक्तादिसिद्ध्यर्थं पूजितो यासुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति मङ्गलम् एषा हृदयस्थो भगवान् मङ्गलाय तनोहरि तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते युगमस्मरामि लाभस्तेषां नयस्तेषां पुरस्तेषां प्रणौर्यः यस्यामिन्देव निस्यामो निष्ठोजनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूते ध्रुवारि तिरुमतिर्मम अनन्याश्चिन्तयन्तो मां ये जना परुपासते तेषां नित्याभियोगानां योगक्षेमं महाम्यहम् स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषोत्तमं नित्यं भजामि शरणं हरिं सर्वेश्वरात्मकारे स्तोत्रेऽस्ते भुवनेश्वरः देवान् सन्तु नासिद्धिं ब्रह्मेशा जनार्दनाः विश्वेशं माधवं गण्यं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिकां त्रिवेणी माधवं सोमं भरद्वाजं च वासुकीं वन्दे अक्षयवटं शेषं प्रयागं तीर्थनायकं वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। स्वस्ति श्रीमन्महागणाधिपतये नमः।